आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। लोकसभायाः अध्यक्षेण ओम बिरलावर्येण संसदः वर्तमान शीतकालसत्रस्य गतिरोध समाप्त्यर्थं विभिन्नानां राजनीतिकदलानां नेतृभिः सह मेलनं कृतम्। नेतारश्च सभायाः सुकरप्रक्रियया चालनाय सहमताः अभवन्। निरन्तरतया पञ्चमे दिवसेऽपि संसदः उभे सदने विनैव कार्यं दिवसपर्यन्ताय स्थगिते। नौसेना प्रमुखः एडमिरल दिनेश के त्रिपाठी वर्येण उक्तं यत् आगामिषु 10 वर्षेषु भारतीय नौसेनायां 96 जलयानानि पण्डुब्बीत्याख्याः अन्तर्जलपोताश्च सम्मिलिताः भविष्यन्ति। गतवर्षस्य तुलनायां निज तथा वाणिज्यिकागाराणां समस्त कृष्णाङ्गारस्य उत्पादनं 12,100 मिलियन टन परिमितात् अधिकम् अभवत्। गतवर्षस्य समानकालस्य तुलनायां प्रायः 35% यावत् वृद्धिः अभवत्। फिलिस्तीनदेशस्य शरणार्थिभ्यः संयुक्तराष्ट्रस्य साहाय्य अथ कार्याभिकरणेन कैरम शालोम मार्ग माध्यमेन गजाक्षेत्रे सहायताभियानं स्थगितमस्ति। मरुस्थलीकरणसङ्कटस्य सामुख्यार्थं विश्वस्य बृहत्तमं संयुक्तराष्ट्रसम्मेलनं सऊदी अरब देशस्य रियाद प्रदेशे अद्यारब्धम्। अपि च पुदुचेरी प्रदेशे फैंगल चक्रवातस्य कारणेन जातया धारासार वर्षया न्यूनातिन्यूनं 4 जनाः कालग्रासभूताः सन्ति। अथ वार्ताः विस्तरेण। उत्तरप्रदेशस्य संभले संजात हिंसा विषयम् एकं प्रमुख व्यापार समूहं विरुध्य च कथितं धनग्रहणस्य आरोपं समेध्य विविध विषयेषु विपक्षीय दलानां निरन्तर कोलाहलानन्तरम् अद्य क्रमशः पञ्चमे दिनेऽपि संसदः द्वयोः सदनयोः कार्यजातं स्थगितम्। लोकराज्यसभे च आदिवसं स्थगितौ स्तः। लोकसभायां यदा प्रथमस्थगनानन्तरं मध्याह्ने 12 वादने सदनस्य पुनः समागमः अभवत् तदापि स्थितिः तथैव आसीत्, यत्र कांग्रेस, समाजवादी, डीएमके आदिदलानां सदस्याः पुनः कोलाहलं कृतवन्तः। कोलाहलस्य मध्ये केन्द्रीय जलपोत मन्त्री सर्वानन्द सोनोवालः तटीय नौकायान विधेयकं 24,200 प्रस्तुतवान्। अध्यक्षपदाधिकारिणा विपक्षेण विभिन्न विषयेषु दत्तानि स्थगन सूचनानि अस्वीकृत्य आन्दोलनशील सदस्यैः सदनस्य कार्याचरणाय आग्रहं कृतं, परं ते ध्यानं न दत्तवन्तः। पश्चात् सदनं पूर्णदिवसाय स्थगितम्। पूर्वम् अद्य प्रातः सदनस्य समागम मात्रेण विपक्षी दलस्य सांसदाः व्यापार समूहं विरुध्य धनग्रहणस्य आरोपान् आरोपयन्तः संभले हिंसा, मणिपुरस्य च स्थितिः इत्यादिषु विषयेषु चर्चां कर्तुम् आग्रहं कुर्वन्तः आसन्। विपक्षीय दलानां निरन्तरं विरोध प्रदर्शनं दृष्ट्वा सभापतिः ओम बिरला सदनस्य कार्याचरणं मध्याह्नपर्यन्ताय स्थगितवान्। राज्यसभायाम् अपि एतादृशाः दृश्याः प्राचलन्, येन कारणेन पूर्वं मध्याह्नपर्यन्तं तत्पश्चात् पूर्णदिवसस्य कृते कार्याचरणं स्थगितम्। प्रातःकाले यदा सदनस्य उपवेशनावधौ श्रीधनखडः विपक्षीय दलानां सांसदैः दत्तानि स्थगनसूचनानि अस्वीकृतवान्। कांग्रेस, डीएमके, समाजवादी पार्टी, वाम, आप इत्यादीनां दलानां सदस्याः सदने कोलाहलस्य स्थितिं निर्मितवन्तः। अध्यक्षस्य सदस्येभ्यः आग्रहं कृतवान् यत् सदनस्य कार्यं कर्तुम् अनुमतिं ददात्विति। कोलाहलपूर्णां दृश्यं सन्दृश्य सः सदनं मध्याह्ने 12 वादनपर्यन्ताय स्थगितवान्। तत्पश्चात् दिवसाय स्थगितवान्। संसदि कार्यजातानाम् अवरोधन् अभिलक्ष्य अद्य केन्द्रीय मन्त्रिणा गिरिराजसिंहेन विपक्षीय दलानाम् उपरि वाक्प्रहारो विहितः। संसदः बहिः वार्तावाहिनीभिः सह सम्भावयन् श्रीसिंहः कांग्रेसस्य अन्येषां च विपक्षिदलानाम् उपरि आरोपयन् उक्तवान् यत् तेषां लोकतन्त्रे विश्वासः नास्तीति। व्यवधानं जनानां धनस्य अपव्ययः अस्तीत्यपि सः आरोपितवान्।
ये विपक्ष को लोकतंत्र में भरोसा नहीं है, कांग्रेस पार्टी सहित। अगर लोकतंत्र में भरोसा होता तो जनता की गाढ़ी कमाई को एडजॉर्न कराकर संसद में अगर जनता के लिए चर्चा नहीं होगी तो ये शोर मचाने के लिए होगा। अपरत्र कांग्रेस दलस्य वरिष्ठ नेत्रा मनीष तिवारी इत्यनेन उक्तं यत् एकं प्रमुख वाणिज्यिकं विरुद्ध कथोचित कोच ग्रहणस्य आरोपं समेत्य विविध विषयेषु विपक्षस्य स्थगन प्रस्तावः सर्वकारेण स्वीकरणीयम् इति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नौसेना प्रमुखः एडमिरल दिनेश के त्रिपाठी वर्येण उक्तं यत् आगामिषु 10 वर्षेषु भारतीय नौसेनायां 96 जलयानानि पण्डुब्बीत्याख्याः अन्तर्जलपोताश्च सम्मिलिताः भविष्यन्ति। सः अवदत् यत् 62 जलयानानि एकः अन्तर्जलपोतश्च निर्माणाधीनः अस्ति इति। अपि च आगामिषु वर्षेषु आत्मनिर्भर भारताभियानान्तर्गतं भारतीय नौसेनायाम् अधिकानि जलयानानि अन्तर्जलपोताश्च सम्मेलितुं प्रयत्नाः क्रियन्ते इति। सः अद्य नवदिल्ल्यां वार्षिक नौसेना दिवसावसरे वार्ताहरैः सह चर्चां कुर्वन् आसीत्। We are building 31 ships here in India, ships and submarines. Acceptance of necessity is there for 31 more in pipeline, which are at various pre-AON stages. But if you add these 63 plus 31, that itself becomes 94. 2 ships are being built in Russia. We are talking of 96 ships and submarines, which are likely to be inducted in the next 10 years. As far as the nuclear submarines are concerned, you're talking of the SSBNs. The first one has had a number of deterrence patrols. Second one is just got commissioned. It is carrying out trials. एडमिरल त्रिपाठी वर्येण आशा प्रकटिता यत् 37,2037 वर्षपर्यन्तं प्रथमः परमाणु सञ्चालितः अन्तर्जलपोतः भारतीय नौसेनायां सम्मिलितः भविष्यति। सः अवदत् यत् त्रयाणां स्कॉर्पियन पण्डुब्बीत्याख्यानाम् अधिग्रहण प्रक्रिया अपि अग्रिमस्तरे अस्ति। INS अरिघाटात् अद्यतन परमाणु सक्षम क्षेपणास्त्र परीक्षण विषये प्रवदन् एडमिरल श्री त्रिपाठी वर्येण उक्तं यत् भारतेन कृत प्रक्षेपणास्त्रस्य परीक्षणं सफलम् अभवदिति। पाकिस्तान नौसेनायाः महत्वाकांक्षिणां नौसैनिक परियोजनानां वर्धमान चिन्तानां विषये नौसेना प्रमुखः अवदत् यत् चीन देशस्य समर्थनेन पाकिस्तान नौसेनाया बहवः युद्धपोताः अन्तर्जलपोताश्च निर्मिताः सन्ति। बहुत सारे उनके जहाज और सबमरीन ये तो चाइना में बन रहे हैं, ये चाइना के हेल्प से बन रहे हैं। इससे तो पता चलता है कि चाइना इंटरेस्टेड है कि पाकिस्तान नेवी को और स्ट्रांग बनाया जाए। वी आर फुली अवेयर ऑफ व्हाट इज हैपनिंग, व्हाट स्टेट, व्हाट इज द लेवल ऑफ देयर डिप्लॉयमेंट, व्हाट इज देयर कांसेप्ट ऑफ ऑपरेशंस, एंड देयरफॉर वी आर ट्विकिंग आवर्स एज वेल टू नेगेट एनी इन्फ्रिंजमेंट इन आवर एरिया ऑफ ऑपरेशंस, एंड वी आर फुली रेडी टू टैकल ऑल थ्रेट्स फ्रॉम आवर नेबर्स। बुधवासरे ओडिशा राज्यस्य पुरीनगरे नौसेना दिवसः आचर्यते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः मुख्यातिथित्वेन अवसरेऽस्मिन् सम्मिलिता भविष्यति। गतवर्षस्य तुलनायां निज तथा वाणिज्यिक आगाराणां समस्त कृष्णांगारस्य उत्पादनं 12,100 मिलियन टन परिमितात् अधिकम् अभवत्। गतवर्षस्य समानकालस्य तुलनायां प्रायः 35% यावत् वृद्धिः अभवत्। केन्द्रीय मन्त्री डॉक्टर मनसुख मंडाविया वर्यः उक्तवान् यत् नरेन्द्र मोदी सर्वकारः स्वास्थ्य क्षेत्रम् अल्पव्ययात्मकं सुलभं च कारयितुम् इच्छति। फिलिस्तीनदेशस्य शरणार्थिभ्यः संयुक्तराष्ट्रस्य साहाय्य अथ कार्याभिकरणेन कैरम शालोम मार्ग माध्यमेन गजाक्षेत्रे सहायताभियानं स्थगितमस्ति। मरुस्थलीकरण संकटस्य सामुख्यार्थं विश्वस्य बृहत्तमं संयुक्तराष्ट्रसम्मेलनं रियाद प्रदेशे अद्यारब्धम्। पुदुच्चेरी प्रदेशे फेंगल चक्रवातस्य कारणेन जातया धारासारवर्षया न्यूनातिन्यूनं 4 जनाः कालग्रासभूताः सन्तीति शोकास्पदी वार्ता अस्ति। इति वार्ताः।